निष्ठेन प्राणस्तौति प्राणं गत्ता प्राणस्ताजां वा स्वाहा यत् असर्पंस्तत्सर्पे अभू यत् नवमे तत् नवनीतम् अभू अग्री यथा तद्घृतम् अभू घृतशिदाराम् अमृतस्य पन्थाम् इन्द्रेण दत्तं प्रयन्तं मारुतवे तत्ताविष्णुरनुपश्यत् पावमानेन तास्तोमेन गायत्र्या वर्तन्या पाशुभिर्योनो धारामेसौ बृहत्तर्थं तृष्टो वा वर्तन्या शुक्रस्य विर्योनुत्सृजामेसौ अग्नेस्ता मात्र्या जगत्या वर्तन्या देवस्ता सवितुर्नयतो जीवातवे जीवनस्याया असौ देवायुष्मन्तोति अमृतेन आयुष्मन्तस्तेषाम् अयम् आयुष्मानस्तु सौ ब्रह्म आयुष्म तद्ब्रह्मणे आयुष्म तस्यायम् आयुष्मानस्तु सौ अग्निरायुष्मान् वनस्पतिभिरायुष्मान् तस्यायम् आयुष्मानस्तु सौ यज्ञे आयुष्मान् सर्वक्षेणाभि आयुष्मान् तस्यायम् आयुष्मानस्तु सौ ओषध्या आयुष्मोति अग्ने आयुष्मोति त्वसामयम् आयुष्मान् अस्तु सौ एवम् अग्ने आयुषि कृते चर्मं पूजो भगवान् संशेषादि माति वास्मा अद्येति शर्मो यच्छो विश्वे देवाजर दृष्टे यथा सुपश्येनो प्राणस्तौति प्राणं दत्तान्तेन जीव बृहस्पते प्राणसौति प्राणं दत्तान्तेन जीव यत्र वर्णो प्राणस्तौति प्राणं दत्तान्तेन जीव। आप पूजा स्थान के सभी दिशाओं को हरे तीर फेंकते हुए ये देवा पुरा संजगुणे मित्रा अरे तिल अरक तो इन्होंने उसमें रखा था ना शायद। नहीं कहाँ है? पास किया। है ना? अरे तो उसको तो बोलतो। तो मुझे नहीं किया। ड्रामा भारी आहे। स्वाहा। अपने आप को भी अब तिलक लगाते हुए पढ़े। अदर्योऽयं यज्ञो अस्तु देवाकोशे जीव्या पश्यो भीमिदानाय विश्वस्मै भूताय द्रौ अस्तु देवास तन्नो खत वद्देवो यज्ञम्। अर्घ फूल चढ़ाते हुए पढ़े। यह वैदे मातु इंद्रस्य ध्रुवा तिष्ठि मुद्रा। ये दो धर्म के तिनके अपने आसन के रूप में डालते हुए पड़े। ध्रुवम ध्रुवेण हवेशा हवे तस्मै तस्मै वो ब्राह्मणस्पति। कलश को आसन डालते हुए पड़े। ध्रुवा ध्रुव ध्रुवा पृथ्वी ध्रुवा सा पर्वतायने ध्रुवं विश्वं यदं जगत् ध्रुवो राजा विश्यामसि। भूमि को तिलक फूल अक्षत लगाते हुए पड़े। मही यदं जगत ध्रुवो राजा विश्यामसि। भूमि को तिलक फूल अक्षत जमीन लगाते हुए पड़े। ध्रुवा पृथ्वी ध्रुवा सा पर्वतायने ध्रुवं विश्वं यदं जगत् ध्रुवो राजा विश्यामसि। भूमि को तिलक फूल अक्षत लगाते तिल और फूल और फूल महीजौ पृथिवी चोनो यमन यज्ञं निक्षेतां पिपरेतानु बरीमवे। आकाश को छींटे डालते हुए बरिथा पर्वतानां क्षेत्रं विवर्षि पृथिवी प्रिया भूमिं प्रवर्ततु महना जुनूष महनी। कलश को अक्षत फूल इत्यादि डालते हुए निश्चित गणपते गणेशोतामाहो विपरतमं कवीनां नोरिते तत्क्रियेति किं च नारे महाम् अर्कं भगवन् चित्रमर्च कुमारं माता युवती समुग्धं गुहा।